प्रिय भक्तों, आज शनिदेव का यह चमत्कारी शक्तिशाली मंत्र सुनते ही आपके दुश्मन के साथ उल्टा होने लगेगा। यानी आपका पापी दुष्ट शत्रु जब भी आपके ऊपर प्रहार करेगा, उस प्रहार से वो खुद आहत हो जाएगा। भक्तों, क्योंकि सनातन धर्म के शास्त्रों के अनुसार शनिदेव को कर्म फलदाता के रूप में जाना जाता है। सभी प्राणियों के कर्म के अनुसार फल प्रदान करने का कार्य करते हैं, ये बात बिल्कुल सत्य है। प्रिय भक्तों, क्या आप भी अपने शत्रुओं से परेशान हैं, अपने दुखों से परेशान हैं? तो आज हम आपके लिए शनिदेव का एक ऐसा ही चमत्कारी मंत्र आपके लिए लेकर आए हैं, जिसका 108 बार श्रवण करते ही आपके सभी शत्रु, सभी दुखों का नाश हो जाएगा। तो आइए प्रिय भक्तों, इस दिव्य चमत्कारी मंत्र का 108 बार पूरा श्रवण कर लेते हैं। बस आपको इस मंत्र को अपने घर या दुकान पर मोबाइल फ़ोन पर चलाकर 108 बार पूरा श्रवण करना है। प्रिय भक्तों, वीडियो पसंद आए तो वीडियो को एक दिल से लाइक जरूर करें। हमारे चैनल संस्कारी सीनू को सब्सक्राइब अवश्य करें। कमेंट में शनिदेव महाराज की जय अवश्य लिखें, जिससे शनिदेव के चरणों में आपकी हाजिरी लग जाएगी। तो प्रिय भक्तों, मंत्र को जिस प्रकार है। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। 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 ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं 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 नमामि शनैश्वरम्। ॐ ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। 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 ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्।